प्रियबालाः नमस्कारः। अद्य वयं सुपदा इति संस्कृतपाठ्यपुस्तकस्य सप्तमं पाठं पठिष्यामः। पाठस्य नाम अस्ति शबर्याः सेवा। बालाः, वयं रामायणस्य विषये जानीमः। शबरी रामस्य प्रिया भक्ता आसीत्। भगवतः रामस्य दर्शनार्थं शबरी किं किं करोति इति वयम् अधुना पाठे पठिष्यामः। सप्तमः पाठः शबर्याः सेवा। शबरी भिल्लकुलीया, सा वने निवसति, मुनीनां सेवां करोति। सा प्रतिदिनं प्रातः शीघ्रम् उत्तिष्ठति, काष्ठानां संग्रहं करोति, कुटीराणां पुरतः स्थापयति, सूर्योदयात् पूर्वं मार्गान् सम्मार्जयति, शिलाखण्डान् अपनयति च। एतादृशीं सेवां का करोति इति कोऽपि न जानाति। सर्वे आश्चर्यम् अनुभवन्ति। एकदा मतङ्गमहर्षिः रहसि स्थित्वा तस्याः सेवां पश्यति, सन्तुष्टः भवति, तस्याः समीपं गच्छति, आशीर्वादं करोति। तस्याः वासाय पर्णकुटीं व्यवस्थापयति, तां सीतारामन्त्रम् उपदिशति, कालः गच्छति, शबरी वृद्धा भवति। श्रीरामः तत् अरण्यम् आगच्छति, शबरी बदरफलानि अर्पयति, रामः तानि खादति, सन्तुष्टः भवति, चिरं जीव इति आशीर्वादं करोति।